श्रीमते रामानुजाय नमः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः तत्र द्रव्याणि पृथिव्यप्तेजो वायवाकाशकालदिगात्ममनांसि न वैव रूपरसगन्धस्पर्शसंख्या परिमाणपृथक्त्वसंयोगविभागपरत्वापरत्वगुरुत्वद्रवत्वस्नेहशब्दबुद्धिसुखदुःखेच्छा द्वेषप्रयत्नधर्माधर्मसंस्काराश्चतुर्विंशतिगुणाः उत्क्षेपणापक्षेपणाकुञ्चनप्रसारणगमनानि पञ्चकर्माणि परमपरञ्चेति द्विविधं सामान्यं नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव समवायस्त्वेक एव अभावश्चतुर्विधः प्रागभावः प्रध्वंसाभावोऽत्यन्ताभावोऽन्याभावश्चेति तत्र गन्धवती पृथिवी सा द्विविधा नित्या अनित्या च नित्या परमाणुरूपा अनित्या कार्यरूपा पुनस्त्रिविधा शरीरेन्द्रियविषयभेदात् शरीरमस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं नाशाग्रवर्ति विषयो मृत्पाषाणादिः शीतस्पर्शवत्य आपः ताश्च द्विविधाः नित्या अनित्याश्च नित्याः परमाणुरूपाः अनित्याः कार्यरूपाः ता पुनस्त्रिविधाः शरीरेन्द्रियविषयभेदात् शरीरं वरुणलोके इन्द्रियं रसग्राहकं रशनं जिह्वाग्रवर्ति विषयः शरीत्समुद्रादिः उष्णस्पर्शवत्तेजः तच्च द्विविधं नित्यमनित्यञ्च नित्यं परमाणुरूपम् अनित्यं कार्यरूपं पुनस्त्रिविधं शरीरेन्द्रियविषयभेदात् शरीरमादित्यलोके प्रसिद्धम् इन्द्रियं रूपग्राहकं चक्षुकृष्णताराग्रवर्ति विषयश्चतुर्विधः भौमदिव्योदर्याकरजभेदात् भौमं बह्न्यादिकम् अविन्धनं दिव्यं विद्युदादि भुक्तस्य परिणामहेतुरुदर्यम् आकरजं सुवर्णादि रूपरहितस्पर्शवान् वायुः सद्विविधो नित्यो नित्यश्च नित्यः परमाणुरूपः अनित्यः कार्यरूपः पुनस्त्रिविधः शरीरेन्द्रियविषयभेदात् शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक्शर्वशरीरवर्ति विषयो वृक्षादिकम्पनहेतुः शरीरान्तः सञ्चारी वायुः प्राणः स चैकोऽप्युपाधिभेदात् प्राणापानादिसंज्ञां लभते शब्दगुणकमाकाशं तच्चैकं विभुनित्यञ्च अतीतादिव्यवहारहेतुः कालः स चैको विभुर्नित्यश्च प्राच्यादिव्यवहारहेतुर्दिक् सा चैका विव्वी नित्या च ज्ञानाधिकरणमात्मा सद्विविधो जीवात्मा परमात्मा चेति तत्रेश्वर सर्वज्ञः परमात्मा एक एव जीवस्तु प्रतिशरीरं भिन्नो विभुर्नित्यश्च सुखाद्युपलब्धिसाधनमिन्द्रियं मनः तच्च प्रत्यात्मनियतत्वादनन्तं परमाणुरूपं नित्यञ्च चक्षुर्मात्रग्राह्यो गुणो रूपं तच्च शुक्लनीलपीतरक्तहरितकपिशचित्रभेदात् सप्तविधं पृथिवीजलतेजो वृत्ति तत्र पृथिव्यां सप्तविधम् अभास्वरशुक्लं जले भास्वरशुक्लं तेजसि रसनाग्राह्यो गुणो रसः स च मधुराम्ललवणकटुकषायतिक्तभेदात् षड्विधः पृथिवीजलवृत्तिः तत्र पृथिव्यां षड्विधः जले मधुर एव घ्राणग्राह्यो गुणो गन्धः सद्विविधः सुरभिरसुरभिश्च पृथिवीमात्रवृत्तिः त्वगिन्द्रियमात्रग्राह्यो गुणः स्पर्शः स च त्रिविधः शीतोष्णानुष्णाशीतभेदात् पृथिव्यप्तेजो वायुवृत्तिः तत्र शीतो जले उष्णस्तेजसि अनुष्णाशीतः पृथिवी वायवोः रूपादिचतुष्टयं पृथिव्यां पाकजमनित्यञ्च अन्यत्रापाकजं नित्यमनित्यञ्च नित्यगतन्नित्यम् अनित्यगतमनित्यम् एकत्वादिव्यवहारहेतुः संख्या सा नवद्रव्यवृत्तिः एकत्वादिपरार्थपर्यन्ता एकत्वं नित्यमनित्यञ्च नित्यगतं नित्यम् अनित्यगतमनित्यं
द्वित्वादिकं तु सर्वत्र नित्यमेव मानव्यवहारसाधारणं कारणं परिमाणं नवद्रव्यवृत्ति तच्चतुर्विधम् अणुमहदीर्घं ह्रस्वञ्चेति पृथग्व्यवहारासाधारणकारणं पृथक्त्वं सर्वद्रव्यवृत्ति संयुक्तव्यवहारहेतुः संयोगः सर्वद्रव्यवृत्तिः संयोगनाशको गुणो विभागः सर्वद्रव्यवृत्तिः परापरव्यवहारासाधारणकारणे परत्वापरत्वे पृथिव्यादिचतुष्टयमनोवृत्तिनि ते द्विविधे दिक्कृते कालकृते चेति दूरस्थे दिक्कृतं परत्वं समीपस्थे दिक्कृतमपरत्वं ज्येष्ठे कालकृतं परत्वं कनिष्ठे कालकृतमपरत्वम् आद्यपतनासमवायिकारणं गुरुत्वं पृथिवीजलवृत्ति आद्यस्यन्दनासमवायिकारणं द्रवत्वं पृथिव्यप्तेजो वृत्ति तद्विविधं सांसिद्धिकं नैमित्तिकञ्च सांसिद्धिकं जले नैमित्तिकं पृथिवी तेजसोः पृथिव्यां घृतादावग्निसंयोगजं द्रवत्वं तेजसि सुवर्णादौ चूर्णादिपिण्डीभावहेतुर्गुणः स्नेहः जलमात्रवृत्तिः श्रोत्रग्राह्यो गुणः शब्दः आकाशमात्रवृत्तिः सद्विविधो ध्वन्यात्मको वर्णात्मकश्चेति तत्र ध्वन्यात्मको भेर्यादौ वर्णात्मकः संस्कृतभाषादिरूपः सर्वव्यवहारहेतुर्ज्ञानं बुद्धिः सा द्विविधा स्मृतिरनुभवश्च संस्कारमात्रजन्यं ज्ञानं स्मृतिः तद्भिन्नं ज्ञानमनुभवः सद्विविधो यथार्थो यथार्थश्चेति तद्वती तत्प्रकारकोऽनुभवो यथार्थः यथा रजते इदं रजतम् इति ज्ञानं सैव प्रमा इत्युच्यते तदभाववती तत्प्रकारकोऽनुभवो यथार्थः यथा शुक्तौ इदं रजतम् इति ज्ञानं सैव अप्रमा इत्युच्यते यथार्थानुभवश्चतुर्विधः प्रत्यक्षानुमित्युपमिति शाब्दभेदात् तत्करणमपि चतुर्विधं प्रत्यक्षानुमानोपमानशब्दभेदात् असाधारणं कारणं करणं कार्यनियतपूर्ववृत्तिकारणं कार्यं प्रागभावप्रतियोगी कारणं त्रिविधं समवाय्यसमवायिनिमित्तभेदात् यत्समवेतं कार्यमुत्पद्यते तत्समवायिकारणं यथा तन्तवः पटस्य पटश्च स्वगतरूपादेः कार्येण कारणेन वा सहैकस्मिन्नर्थे समवेतं सत्कारणम् असमवायिकारणं यथा तन्तुसंयोगः पटस्य तन्तुरूपं पटगतरूपस्य च तदुभयभिन्नं कारणं निमित्तकारणं यथा तूरीवेमादिकं पटस्य तदेतत्त्रिविधकारणमध्ये यदसाधारणं कारणं तदेव करणं तत्र प्रत्यक्षज्ञानकरणं प्रत्यक्षम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षं तद्विविधं निर्विकल्पकं सविकल्पकञ्च तत्र निष्प्रकारकं ज्ञानं निर्विकल्पकं यथेदं किञ्चित् सप्रकारकं ज्ञानं सविकल्पकं यथा डित्थोऽयं ब्राह्मणोऽयं श्यामोऽयमिति प्रत्यक्षज्ञानहेतुरिन्द्रियार्थसन्निकर्षः षड्विधः संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः समवायः समवेतसमवायः विशेषणविशेष्यभावश्चेति चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः घटरूपप्रत्यक्षजनने संयुक्तसमवायः षण्निकर्षः चक्षुःसंयुक्ते घटे रूपस्य समवायात् रूपत्वसामान्यप्रत्यक्षे संयुक्तसमवेतसमवायः सन्निकर्षः चक्षुःसंयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् श्रोत्रेण शब्दसाक्षात्कारे समवायः सन्निकर्षः कर्णविवरवर्त्याकाशस्य श्रोत्रत्वात् शब्दस्याकाशगुणत्वात् गुणगुणिनोश्च समवायात् शब्दत्वसाक्षात्कारे समवेतसमवायः सन्निकर्षः श्रोत्रसमवेते शब्दे शब्दत्वस्य समवायात् अभावप्रत्यक्षे विशेषणविशेष्यभावः सन्निकर्षः घटाभाववद्भूतलम् इत्यत्र चक्षुःसंयुक्ते भूतले घटाभावस्य विशेषणत्वात् एवं षण्निकर्षषट्कजन्यं ज्ञानं प्रत्यक्षं तत्करणमिन्द्रियं तस्मादिन्द्रियं प्रत्यक्षप्रमाणमिति सिद्धम्। श्रीमते रामानुजाय नमः। अनुमितिकरणमनुमानं परामर्शजन्यं ज्ञानमनुमितिः व्याप्तिविशिष्टपक्षिधर्मता ज्ञानं परामर्शः यथा वह्निव्याप्य धूमवानयं पर्वत इति ज्ञानं परामर्शः
तज्जन्यं पर्वतो वह्निमान् इति ज्ञानमनुमितिः यत्र यत्र धूमस्तत्र तत्राग्निरिति साहचर्यनियमो व्याप्तिः व्याप्यस्य पर्वतादिवृत्तित्वं पक्षधर्मताम् अनुमानं द्विविधं स्वार्थं परार्थं च तत्र स्वार्थं स्वानुमिति हेतुः तथा हि स्वयमेव भूयो दर्शनेन यत्र यत्र धूमस्तत्र तत्राग्नि इति महानसादो व्याप्तिं गृहीत्वा पर्वतसमीपं गतस्तद्गते चाग्नौ सन्दिहानः पर्वते धूमं पश्यन् व्याप्तिं स्मरति यत्र यत्र धूमस्तत्र तत्राग्निरिति तदनन्तरं वह्निव्याप्य धूमवानयं पर्वत इति ज्ञानमुत्पद्यते अयमेव लिङ्गपरामर्श इत्युच्यते तस्मात् पर्वतो वह्निमान् इति ज्ञानमनुमितिरुत्पद्यते तदेतत् स्वार्थानुमानं यत्र स्वयं धूमादग्निमनुमानाय परं प्रतिबोधयितुं पञ्चावयववाक्यं प्रयुङ्क्ते तत्परार्थानुमानं यथा पर्वतो वह्निमान् धूमवत्वात् यो यो धूमवान् स स वह्निमान् यथा महानसं तथा चायं तस्मात् तथा इति अनेन प्रतिपादितात् लिङ्गात् परोऽग्निं प्रतिपद्यते प्रतिज्ञाहेतूदाहरणोपनयनिगमनानि पञ्चावयवाः पर्वतो वह्निमान् इति प्रतिज्ञां धूमवत्वादिति हेतुः यो यो धूमवान् स सोऽग्निमान् यथा महानसम् इत्युदाहरणं तथा चायमित्युपनयः तस्मात् तथा इति निगमनं स्वार्थानुमिति परार्थानुमित्योर्लिङ्गपरामर्श एव करणं तस्माल्लिङ्गपरामर्शोऽनुमानं लिङ्गं त्रिविधम् अन्वयव्यतिरेकी केवलव्यतिरेकी चेति अन्वयेन व्यतिरेकेण च व्याप्तिमदन्वयव्यतिरेकी यथा वह्नौ साध्ये धूमवत्वं यत्र धूमस्तत्राग्निर्यथा महानसमित्यन्वयव्याप्तिः यत्र वह्निर्नास्ति तत्र धूमोऽपि नास्ति यथा महारथ इति व्यतिरेकव्याप्तिः अन्वयमात्रव्याप्तिकं केवलान्वये यथा घटोऽभिधेयः प्रमेयत्वात् पटवदिति अत्र प्रमेयत्वाभिधेयत्वयोर्व्यतिरेकव्याप्तिर्नास्ति सर्वस्यापि प्रमेयत्वादविधेयत्वाच्च व्यतिरेकमात्रव्याप्तिकं केवलव्यतिरेकी यथा पृथिवीतरेभ्यो भिद्यते गन्धवत्वात् यदि तरेभ्यो न भिद्यते न तद्गन्धवत् यथा जलं न चेयं तथा तस्मान्न तथेति अत्र यद्गन्धवत् तदितरभिन्नम् इत्यन्वयदृष्टान्तो नास्ति पृथिवीमात्रस्य पक्षत्वात् सन्दिग्धसाध्यवान् पक्षः यथा धूमवत्वे हेतौ पर्वतः निश्चितसाध्यवान् स पक्षः यथा तत्रैव महानसं निश्चितसाध्याभाववान् विपक्षः यथा तत्रैव महारथः सव्यभिचारविरुद्धसत्प्रतिपक्षाः सिद्धवादिताः पञ्चहेत्वाभासाः सव्यभिचारो नैकान्तिकः सत्रिविधः साधारणानुपसंहारिभेदात् तत्र साध्याभाववद्वृत्तिः साधारणो नैकान्तिकः यथा पर्वतो वह्निमान् प्रमेयत्वादिति अत्र प्रमेयत्वस्य वह्न्यभाववतीरदे विद्यमानत्वात् सर्वसपक्षविपक्षव्यावृत्तः पक्षमात्रवृत्तिरसाधारणः यथा शब्दो नित्यशब्दत्वादिति शब्दत्वं सर्वेभ्यो नित्येभ्यो नित्यभ्यश्च व्यावृत्तं शब्दमात्रवृत्ति अन्वयव्यतिरेकदृष्टान्तरहितोऽनुपसंहारे यथा सर्वमनित्यं प्रमेयत्वात् अत्र सर्वस्यापि पक्षत्वात् दृष्टान्तो नास्ति साध्याभावव्याप्तो हेतुर्विरुद्धः यथा शब्दो नित्यः कृतकत्वात् घटवदिति कृतकत्वं हि नित्यत्वाभावेनानित्यत्वेन व्याप्तं यस्य साध्याभावसाधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः यथा शब्दो नित्यः श्रावणत्वात् शब्दत्ववदिति शब्दो नित्यः कार्यत्वात् घटवदिति असिद्धस्त्रिविधः आश्रयासिद्धः स्वरूपासिद्धो व्याप्यत्वासिद्धश्चेति आश्रयासिद्धो यथा गगनारविन्दं सुरभ्यरविन्दत्वात् सरोजारविन्दवत् अत्र गगनारविन्दमाश्रयः स च नास्त्येव स्वरूपासिद्धो यथा शब्दो गुणश्चाक्षुषत्वात् अत्र चाक्षुषत्वं शब्दे नास्ति शब्दस्य श्रावणत्वात् सोपाधिको हेतुर्व्याप्यत्वासिद्धः साध्यव्यापकत्वे सति साधनाव्यापकत्वमुपाधिः साध्यसामानाधिकरणात्यन्ताभावप्रतियोगित्वं साध्यव्यापकत्वं साधनवन्निष्ठात्यन्ताभावप्रतियोगित्वं साधनाव्यापकत्वं यथा पर्वतो धूमवान् वह्निमत्वादित्यत्र आर्द्रेन्धनसंयोग उपाधिः
तथा हि यत्र धूमस्तत्रार्धेन्धनसंयोग इति साध्यव्यापकत्वं यत्र वह्निर्नास्ति तत्रार्धेन्धनसंयोगो नास्ति अयोगो लके आर्धेन्धनसंयोगाभावादिति साधनाव्यापकत्वम् एवं साध्यव्यापकत्वे सति साधनाव्यापकत्वात् आर्धेन्धनसंयोग उपाधिः सोपाधिकत्वात् वह्निमत्वं व्याप्यत्वात् सिद्धं यस्य साध्याभावः प्रमाणान्तरेण पक्षे निश्चितः स बाधितः यथा वह्निरनुष्णोद्रव्यत्वादिति अत्र अनुष्णत्वं साध्यं तदभाव उष्णत्वं स्पार्शनप्रत्यक्षेण गृह्यते इति बाधितत्वम् उपमितिकरणमुपमानं संज्ञासंज्ञिसम्बन्धज्ञानमुपमितिः तत्करणं सादृश्यज्ञानम् अतिदेशवाक्यार्थस्मरणमवान्तरव्यापारः तथा हि कश्चित् गवयपदार्थमजानन् कुतश्चिदारण्यकपुरुषात् गोसदृशो गवय इति श्रुत्वा वनं गतो गोसदृशपिण्डं पश्यन् वाक्यार्थं स्मरति तदनन्तरमसौ गवयशब्दवाच्य इत्युपमितिरुत्पद्यते आप्तवाक्यं शब्दः आप्तस्तु यथार्थवक्ता वाक्यं पदसमूहः यथा गामानयेति शक्तं पदम् अस्मात् पदादयमर्थो बोधव्य इति ईश्वरसङ्केतः शक्तिः आकाङ्क्षा योग्यता सन्निधिश्च वाक्यार्थज्ञानहेतुः पदस्य पदान्तरव्यतिरेकप्रयुक्तान्वयाननुभावकत्वमाकाङ्क्षा अर्थावाधो योग्यता पदानामविलम्बेनोच्चारणं सन्निधिः आकाङ्क्षादिरहितं वाक्यमप्रमाणं यथा गौरश्वपुरुषो हस्तीति न प्रमाणम् आकाङ्क्षाविरहात् अग्निना सिञ्चतीति न प्रमाणं योग्यताविरहात् प्रहरे प्रहरे असहोच्चारितानि गामानयेत्यादिपदानि न प्रमाणं सान्निध्याभावात् वाक्यं द्विविधं वैदिकं लौकिकञ्च वैदिकमीश्वरोक्तत्वात् सर्वमेव प्रमाणं लौकिकं त्वाप्तोक्तं प्रमाणम् अन्यदप्रमाणं वाक्यार्थज्ञानं शाप्तज्ञानं तत्करणं शब्दः अयथार्थानुभवस्त्रिविधः संशयविपर्ययतर्कभेदात् एकस्मिन् धर्मिणि विरुद्धनाना धर्मवैशिष्ट्यावगाहि ज्ञानं संशयः यथा स्थाणुर्वा पुरुषो वेति मिथ्याज्ञानं विपर्ययः यथा सुक्ताविदं रजतमिति व्याप्यारोपेण व्यापकारोपस्तर्कः यथा यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यादिति स्मृतिरपि द्विविधा यथार्था अयथार्था च प्रमाजन्या यथार्था अप्रमाजन्या अयथार्था सर्वेषामनुकूलतया वेदनीयं सुखं प्रतिकूलतया वेदनीयं दुःखम् इच्छा कामः क्रोधोत्वेषः कृतिः प्रयत्नः विहितकर्मजन्यो धर्मः निषिद्धकर्मजन्यस्त्वधर्मः बुद्ध्यादयो अष्टौ आत्ममात्रविशेषगुणाः बुद्धीच्छाप्रयत्नाद्विविधाः नित्या अनित्याश्च नित्या ईश्वरस्य अनित्या जीवस्य संस्कारस्त्रिविधः वेगो भावनास्थितिस्थापकश्चेति वेगः पृथिव्यादिचतुष्टयमनोवृत्तिः अनुभवजन्या स्मृतिर्हेतुर्भावना आत्ममात्रवृत्तिः अन्यथा कृतस्य पुनस्तादवस्थ्यापादकः स्थितिस्थापकः कटादिपृथिवीवृत्तिः चलनात्मकं कर्म ऊर्ध्वदेशसंयोगहेतुरुत्क्षेपणम् अधोदेशसंयोगहेतुरपक्षेपणं शरीरसन्निकृष्टसंयोगहेतुराकुञ्चनं विप्रकृष्टसंयोगहेतुः प्रसारणम् अन्यत् सर्वं गमनं नित्यमेकमनेकानुगतं सामान्यं द्रव्यगुणकर्मवृत्ति तद्विविधं परापरभेदात् परं सत्ता अपरं द्रव्यत्वादिः नित्यद्रव्यवृत्तयो व्यावर्तका विशेषाः नित्यसम्बन्धसमवायः अयुतसिद्धवृत्तिः ययोर्द्वयोर्मध्ये एकमविनश्यदवस्थमपराश्रितमेवावतिष्ठते तावयुतसिद्धौ यथा अवयवावयविनौ गुणगुणिनौ क्रियाक्रियावन्तौ जातिव्यक्तिविशेषनित्यद्रव्ये चेति अनादिः शान्तः प्रागभावः उत्पत्तेः पूर्वं कार्यस्य सादिरनन्तः प्रध्वंसः उत्पत्त्यन्तरं कार्यस्य त्रैकालिकसंसर्गावच्छिन्नप्रतियोगिताकोऽत्यन्ताभावः यथा भूतले घटो नास्ति इति तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताकोऽन्यभावः यथा घटः पटो न भवति इति सर्वेषां पदार्थानां यथायतमुक्तेष्वन्तर्भावात् सप्तैव पदार्था इति सिद्धं काणादन्यायमतयोर्बालव्युत्पत्तिसिद्धये अन्नं भट्टेन विदुषा रचितस्तर्कसङ्ग्रहः
श्रीमते रामानुजाय नमः। जय श्रीमन्नारायण।